एवं लक्षणां सप्रपञ्चं निरूप्य इदानीं व्यञ्जननिरूपणम् आरभ्यते। ननु व्यञ्जना कः पदार्थः उच्यते मुख्यार्थबाधनिरपेक्षबोधजनको मुख्यार्थसम्बद्ध असम्बद्धसाधारणः प्रसिद्ध अप्रसिद्धार्थविषयको वक्त्रादिवैशिष्ट्यज्ञानप्रतिभाद्युद्बुद्धः संस्कारविशेषो व्यञ्जना इति। व्यञ्जनायाः विवरणार्थं प्रथमं चोद्यं क्रियते। ननु व्यञ्जना कः पदार्थः इति। तत्र उच्यते संस्कारविशेषो व्यञ्जना। संस्कारविशेषो व्यञ्जना इति मुख्यं वाक्यं। कीदृशः संस्कारविशेषः इति चेत् मुख्यार्थबाधनिरपेक्षबोधजनकः। मुख्यार्थबाधनिरपेक्षबोधजनकः संस्कारविशेषः। मुख्यार्थः शक्यर्थः। शक्यार्थस्य बाधः तं न आपेक्षते इति मुख्यार्थबाधनिरपेक्षः। मुख्यार्थः शक्यार्थः, शक्त्या लब्धः अर्थः, तस्य बाधः तं न आपेक्षते इति मुख्यार्थबाधनिरपेक्षः बोधः बोधजनकः। तादृशस्य बोधस्य जनकः जनका वृत्तिः व्यञ्जना इत्युच्यते। एवञ्च मुख्यार्थस्य बाधां विना अपि यत्र अन्यया अपरया वृत्त्या वाक्यार्थबोधः जायते तादृशसंस्कारविशेषः व्यञ्जना इत्युच्यते। अनन्तरं पुनः कीदृशः मुख्यार्थसम्बद्ध असम्बद्धार्थसाधारणः। मुख्यार्थेन सम्बन्धेऽपि व्यञ्जना स्यात्, मुख्यार्थेन सम्बन्ध अभावेऽपि व्यञ्जना स्यात्। तदुक्तं व्यञ्जना संस्कारविशेषः मुख्यार्थसम्बद्धः। संस्कारविशेषः कदाचित् मुख्यार्थ असम्बद्धः। एवं मुख्यार्थसम्बन्धं विना अपि साधारणया किं जायते व्यञ्जना जायते। तादृशः संस्कारविशेषः। प्रसिद्ध अप्रसिद्धविषयकः संस्कारविशेषः। कदाचित् प्रसिद्धार्थकः भवति, कदाचित् तु अप्रसिद्धार्थकोऽपि भवति। पुनः वक्त्रादिवैशिष्ट्य ज्ञानप्रतिभाद्युद्बुद्धः। वक्त्रादिवैशिष्ट्यं वक्ता तस्य वैशिष्ट्यं वैलक्षण्यं तस्य ज्ञानं वक्त्रादिवैशिष्ट्यज्ञानं वक्त्रादिवैशिष्ट्यज्ञानं च प्रतिभा च वक्त्रादिवैशिष्ट्यज्ञानप्रतिभे आदिः। वक्त्रादिवैशिष्ट्यज्ञानप्रतिभे आदिनि यस्य वक्त्रादिवैशिष्ट्यज्ञानप्रतिभादयः अथवा प्रतिभादिः समुदायः तेन उद्बुद्धः प्रतीतः। तथा च वक्तुः वैशिष्ट्यज्ञानं आदिशब्देन अत्र काक्वादीनां ग्रहणं भवति इति काव्यप्रकाशोक्तरीत्या काक्वादीनां ग्रहणं भवति इति उच्यते। तादृशेन आत्मनः प्रतिभया च वक्त्रादिविशेषज्ञानेन आत्मनः प्रतिभया च यद् ज्ञानं भवति, यः बोधः भवति, तत्प्रतिपादका वृत्तिः व्यञ्जना इत्युच्यते। तत्र लक्षणायाः भेदः प्रतिपादितः विशेषणेन। तद्वत् शक्त्या भेदोऽपि प्रतिपादितः। प्रथमं तावदुक्तं मुख्यार्थबाधनिरपेक्षबोधजनकः इति। मुख्यार्थस्य यत्र बाधा नास्ति,
मुख्यार्थस्य बाधां न अपेक्षते तत्रापि व्यञ्जन वर्तते तादृशसंस्कारविशेषोऽपि व्यञ्जन इत्युक्तं। तत्र लक्षणादौ मुख्यार्थबाधे सत्येव भवति। यत्र मुख्यार्थस्य बाधा भवति तत्रैव लक्षणा। अत्र तु मुख्यार्थस्य बाधा न आवश्यकी इति बाधरहितः इत्युच्यते। तत्र उदाहरणमपि वक्तुं शक्यते। तत्र काव्यप्रकाशे ध्वनिकाव्यस्य उदाहरणमुक्तं। चन्दनच्युत स्तनतडं निर्मुक्तरागोधरः इत्यादि। तेन च स्नानार्थं वापीं गतासि इति मुख्यार्थः। स्नानार्थं वापीं गतासि न पुनः तस्य अन्तिके अथमस्य तस्य अन्त्यके इति अर्थबोधः। तत्र मुख्यार्थबाधः नास्ति। कुतः? चन्दनच्युत्यादिकं स्नानेनापि भवति इत्यतः तत्र मुख्यार्थबाधः नास्ति। मुख्यार्थबाध अभावेपि किं स्वीक्रियते? लक्ष्यार्थः बाध अभावेपि अन्यः अर्थः स्वीक्रियते। कः अन्यः अर्थः? तस्य समीपे रन्तुमेव गतासि न तु स्नानार्थं गतासि इति अन्यस्य अर्थस्य बोधः सा व्यञ्जनावृत्त्या भवति इति। मुख्यार्थबाध अभावेपि अत्र व्यङ्ग्यार्थस्य प्रतीतिः वर्तते। एवं प्रतीतेः वर्तमानत्वात् अत्र तादृशी वृत्तिः किमुच्यते? व्यञ्जना इति उच्यते इति लक्षणायाः भेदः तत्र वर्तते। लक्षणा तु उक्त एव गङ्गायां घोषः इत्यादौ गङ्गायां प्रवाहे घोषः न सम्भवति इति विरोधसद्भावादेव लक्षणा स्वीक्रियते। अत्र तु तस्य आवश्यकता नास्ति इति। पुनः मुख्यार्थसम्बद्ध असम्बद्धसाधारणः तदपि लक्षणायाः व्यञ्जनायाः भेद उच्यते। मुख्यार्थसम्बन्धे सत्येव लक्षणा भवति। सादृश्यं सामीप्यम् इत्यादि तास्त्याद् तादर्थ्याद् इत्यादि उक्तं। तादृश सम्बन्धे सत्येव लक्षणया अन्यस्य अर्थस्य प्रतीतिः। अत्र तु सादृश्यादिकं न आवश्यकं। मुख्यार्थेन येनकेनापि प्रकारेण सम्बन्धो न आवश्यकः इत्यनेनापि व्यञ्जनायाः लक्षणादौ भेदः। तत्र इदम् उदाहरणं वक्तुं शक्यते इत्युच्यते। गदन्द्वयं सम्प्रति शोचनीयतां समागमप्रार्थनया कपालिनः इत्युच्यते। गदन्द्वयं सम्प्रति शोचनीयतां समागमप्रार्थनया कपालिनः। तत्र कपालिशब्द तत्र वाच्यार्थः कपालिशब्दो वा अस्तु पिनाकिशब्दो वा अस्तु वाच्यार्थः शिवः। तत्र शिवेन सम्बन्ध अभावेपि मुख्यार्थेन सम्बन्ध अभावेपि कपालिनः समागमप्रार्थनया इत्युक्तत्वात् कपालिनः इति प्रयोगात् कपालधारी भवति असौ। कपालस्य दर्शनं स्पर्शनम् इत्यादिकम् अशुद्धि। अतः तस्य शिवस्य निन्दा व्यज्यते। कपालिनः इति प्रयोगात् शिवस्य निन्दा व्यज्यते। अतः तत्र व्यञ्जना अस्ति। तस्य मुख्यार्थेन सम्बन्धः नास्ति इति द्वितीयस्य उदाहरणं भवति। एवञ्च अत्र मुख्यार्थबाधनिरपेक्ष अर्थबोधजनकः मुख्यार्थसम्बद्ध असम्बद्धार्थसाधारणः इति द्वयमपि व्यञ्जनायाः लक्षणादौ भेदः उक्तः। तदनन्तरं प्रसिद्ध अप्रसिद्ध इति। प्रसिद्ध अप्रसिद्ध इत्येतत् शक्तेः बोधः उच्यते। शक्तिः मुख्यार्थबोधकः। अत्र तु मुख्यार्थस्य अमुख्यार्थस्य च बोधः स्यात् इति व्यञ्जनायाः शक्तेः बोधः प्रतिपादितः। तदनन्तरं
वक्त्रादिवैशिष्ट्यम् इत्यादि उक्तं। वक्त्रादिवैशिष्ट्यम् इति आदिशब्देन काक्वादिकम् उच्यते इति अत्र वर्तते। काक्वादिकम् उच्यते। काकु नाम तत्र काकोरेव एकमेव उदाहरणं वक्ष्यामि। सर्वेषाम् उदाहरणानां वक्तव्यत्वे अत्र अवसरः नास्ति। अतः काकु नाम शब्दस्य विकारद्योतनार्थं शब्दस्य भिन्नरूपत्वं तदेव काकुशब्देन उच्यते। तत्र वेणिसंहारे अयं श्लोकः। मध्नामि कौरवशतं समरेण भीमः सुयोधनस्य दुःशासनस्य रुधिरं न पिबाम्युरस्तः सञ्चूर्णयामि गदया न सुयोधनोरुं सन्धिं करोतु भवतां नृपतिक्पणेन इति। तत्र नञि काकुः। मध्नामि कौरवशतं समरे न भीमः। भीमः समरे कौरवशतं न मध्नामि। दुःशासनस्य रुधिरं न पिबामि उरस्तः। दुःशासनस्य उरतः रुधिरं न पिबामि। सञ्चूर्णयामि गदया न सुयोधनोरुं। सुयोधनोरुं गदया न सञ्चूर्णयामि भवतां नृपतिः सन्धिं करोतु इत्युच्यते। तत्र रुधिरं न पिबामि, सुयोधनोरुं न सञ्चूर्णयामि, कौरवशतं न मध्नामि इति सर्वत्रापि नञि काकुः। तेन काकुः च अवश्यं मध्नाम्येव, रुधिरं पिबाम्येव, दुर्योधनस्य ऊरुं सञ्चूर्णयाम्येव इत्याद्यर्थः सिद्ध्यति। विपरीतार्थः सिद्ध्यति काक्वा इत्युच्यते। काक्वादिकं च अथ नैयायिकैः उच्यते। वैयाकरणैः लक्षणा न स्वीक्रियते इत्युक्तं। तद्वत् नैयायिकैः व्यञ्जना न स्वीक्रियते। व्यञ्जना लक्षणया गतार्था इति तैः उच्यते। यत्तु तार्किकाः लक्षणयैव गतार्था व्यञ्जनेति न सा स्वीकार्येत्याहुः। लक्षणया एव व्यञ्जना गतार्था इति सा व्यञ्जना न स्वीकार्या इति तार्किकाः नैयायिकाः ऊचुः। तन्न समीचीनं तन्न इति पूर्वमेव उक्तं। व्यञ्जनायाः लक्षणा यत्र उक्ता तेनैव लक्षणायाः भिन्ना एव भवति व्यञ्जना इति बोध्यता। लक्षणाया तदेव उच्यते। लक्षणायाः मुख्यार्थबाधा पूर्वकाल लक्ष्यार्थबोधकत्वात्। लक्षणया मुख्यार्थबाधपूर्वक। मुख्यार्थस्य बाधः तत्र प्रथमं वक्तव्यः। मुख्यार्थबाधपूर्वक एव लक्ष्यार्थबोधः। कुत्र? लक्षणायां। व्यञ्जनायां तु पूर्वोक्तरीत्या मुख्यार्थस्य बाधः न आवश्यकः। मुख्यार्थबाध अभावेपि किं वक्तुं शक्यते? व्यञ्जना वक्तुं शक्यते। तद्वत् मुख्यार्थसम्बन्धार्थ एव। मुख्यार्थसम्बन्धः गङ्गायां घोषः इत्युक्तौ तीरे लक्षणा स्वीक्रियते। कुतः? तीरस्य गङ्गा सामीप्यात् लक्षणा स्वीक्रियते। गौरवाहिकः इत्यत्र वाहिकस्य गोसादृश्यात् तत्र लक्षणा स्वीक्रियते। तथा च सादृश्यसामीप्यादि सम्बन्धः यत्र अस्ति तत्रैव लक्षणा। सम्बन्धाभावेपि का प्रवर्तते? व्यञ्जना प्रवर्तते इति भेदः। लक्षणया मुख्यार्थबाधपूर्वक लक्ष्यार्थबोधकत्वात् मुख्यार्थसम्बन्धार्थस्यैव लक्षणया बोधकत्वात् व्यञ्जनायाः आतथात्वेन तदनन्तर्भावात् इति। अतथात्वेन तथा न भवति। व्यञ्जना तथा न भवति। कीदृश न भवति? लक्षणावत् न भवति।
അധഃ അധധാത്വാത് തദനന്തർഗതത്വാത് തദന്തർഗതത്വം ലക്ഷണായാം അന്തർഗതത്വം കസ്യ ന ഭവതി വ്യഞ്ജനായാः ന ഭവതി. അത്ര കേചിത് അനുമാനെ അന്തർഭവതി വ്യഞ്ജന ഇത്യപി ഉച്യത്തെ. അനുമാനെ അന്തർഭവതി ഇതി തത്ര ഹി ഇതാ അയം ശ്ലോകഃ ഭ്രമധാർമ്മിക സശുനകോ അദ്യ മാരിതസ്തേന ഗോദാവരീ കച്ഛ കുഞ്ച വർത്തിന ദൃപ്തസിംഹേന ഇതി. ഭ്രമധാർമ്മിക സഹ ശുനകഃ അദ്യ ഗോദാവരീ കച്ഛ കുഞ്ചഗതേന അഥവാ വാസിന ദൃപ്തസിംഹേന മാരിതഃ ഇതി. അത്ര സ്വൈരിണ്യാः ഇദം വചനം തസ്യാः സ്വൈരവിഹാരസ്യ ബാധാ മാഭൂത് ഇത്യേവമർത്ഥം തസ്യ സാധോः അത്ര ഭ്രമണനിരോധः ക്രിയത്തെ. ഭ്രമണനിരോധ एव ക്രിയത്തെ. परन्तु तत्र वाक्यं कथं भ्रमधार्मिक इति. भवतः शुनकाद भयाद न भ्रमणं क्रियते. इदानीं तु शुनकः हतः. केन हतः? सिंहेन हतः. तथा च शुनकः हतः इति हेतोः यथेष्टं भ्रमणं कुरु इति तत्र अर्थः वर्तते. तेन च भ्रमणं मा कार्षीः इति विरुद्धार्थः व्यञ्जनया सिद्ध्यति. अत्र भ्रमणं मा कार्षीः इति व्यञ्जनया लभ्यते. भ्रमणे कृते तु स्वैरिण्याः यथेष्टं कार्यं कर्तुं न शक्यते इत्यतः भ्रमणनिषेधः कर्तव्यः. तदेव उद्देशः. अतः तत्र भ्रमधार्मिक इत्युक्तौ भ्रमणं मा कुर्या इति अर्थः व्यज्यते. तत्र व्यञ्जनस्वीकारे एवमर्थः. तत्र अनुमानम् उक्तं. गोदावरीतीरं भीरुभ्रमण अयोग्यम् इति साध्यं. गोदावरीतीरं भीरुभ्रमण अयोग्यं. तत्र हेतुः भयकारणसत्वात्. भयकारणं सिंहोपलब्धिः. सिंहोपलब्धिरूप भयकारणसत्वात्. यद्यद् भीरुजन भ्रमणयोग्यं तत्तद् भयकारण अभाववत् इति. यद्यद् भीरुजन भ्रमणयोग्यं तत्तद् भयकारण अभाववत्. अयं न तथा. अयं गोदावरीतीरः न तथा. न तथा न तथा भयरहितवत् न. तस्मात् तथा. तस्मात् तथा भ्रमण अयोग्यम् इति. भ्रमण अयोग्यम्. एवं च एवं तत्र अनुमानं कृतं. गोदावरीतीरं भीरुभ्रमण अयोग्यं भयकारणत्वात् सिंहसत्वात्. यद्यद् भीरुभ्रमणयोग्यं तत्तद् भयकारण अभाववत् भवति. अयं गोदावरीतीरं तु न तथा. न तथा भयकारण अभाववत् न. तस्मात् तथा. तस्मात् तथा भीरुभ्रमणयोग्यं न भवति इति. एवम् अनुमान उक्तः. तादृश अनुमानं तु न सम्भवति हेतु अभासत्वात् इत्युच्यते. अत्र यः हेतुः उक्तः तत्र हेतुः उक्तः भयकारणत्वात् सिंहोपलम्भात् इति. तथा च भयकारणत्वात् सिंहोपलब्धेः इत्येतत् हेतुः हेत्वाभास एव
न तु शुद्धहेतुः। तत्र अनेकान्तिकत्वम् उच्यते। अनेकान्तिकत्वं कथम् अनेकान्तिकत्वं? यद्यपि भयकारणं वर्तते तथापि अन्येन केनापि कारणेन भीरोरपि तत्र भ्रमणं स्यात्। राजाज्ञा तत्र वर्तते, राज्ञा उक्तं भवता तत्र गन्तव्यं, त्वया तत्र गन्तव्यम् इत्युक्तं। तदानीं यद्यपि भीरुः सिंहादभयं वर्तते तदापि तस्य तत्र भ्रमणं स्यात्। अथवा कामिनीदर्शनं स्यात् इति भावनयापि भीरोरपि तादृशस्थले भ्रमणं स्यात् इत्यतः अनेकान्तिकः। पुनरपि तत्र सिंहः वर्तते इत्यत्र किं प्रमाणं? तत्र प्रत्यक्षं न प्रमाणम्, अनुमानमपि न प्रमाणं। सिंहः अस्ति इत्यत्र अनुमानं न प्रमाणं, किन्तु कया उक्तः सिंहः अस्ति इति? अनया स्वैरिण्या उक्तः। तथा च तादृशव्यक्तिवैशिष्ट्यात् तत्र स्वैरिण्या उक्तः इत्यनेन आप्तवाक्यत्व अभावात् तत्र सिंहः अस्ति इत्यत्र प्रमाणं नास्ति। तथा च प्रत्यक्षाद्वा अनुमानाद्वा आप्तवाक्यत्वाद्वा तत्र सिंहः अस्ति इत्यत्र प्रमाणं नास्ति। अतः तत्र अनुमानमपि न युज्यते इति व्यञ्जनेव स्वीकर्तव्या इति उक्तं भवति। एवं व्यञ्जना नाम आवश्यकमेव लक्षणया अनुमानेन वा न गतार्था व्यञ्जना इत्युक्तं भवति। अथ परमप्रधानः विषयः स्फोटसिद्धान्तः इदानीम् आरभ्यते। स्फोटः भाष्यादौ बहुशः प्रतिपादितः भवति। तत्र प्रथमं तावत् इदं वक्तव्यं, शब्दः कः? गौरित्यत्र कः शब्दः इति भाष्यकारेण पस्पशानिके वर्णितं भवति। गौः इत्यत्र कः शब्दः? तत्र येन उच्चारितेन सास्नालाङ्गूलककुतघुरविषाणिना सम्प्रत्ययो भवति सः शब्दः इत्युक्तं प्रथमं सिद्धान्तिना। येन उच्चारितेन सास्नालाङ्गूलककुतघुरविषाणिनां सम्प्रत्ययो भवति सः शब्दः। तत्र उच्चारितेन इत्यस्य कण्ठादौ देशेषु वायुभिघातेन अभिव्यक्तेषु इत्यर्थश्च उक्तः। तेन च उच्चारितेन इत्यस्य अभिव्यक्तेन कण्ठताल्वादिषु वायुभिघातेन अभिव्यक्तेन शब्देन अर्थस्य प्रतिपत्तिः इत्युक्तं। तदनन्तरम् अथवा प्रतीतपदार्थकत्वात् लोके ध्वनिशब्दः इत्युक्तं। प्रतीतपदार्थकत्वात् लोके ध्वनिः शब्दः इत्युक्तं। तथा च अप्रधानत्वेन ध्वनेरपि शब्दत्वम् उक्तं भवति। सामान्यजनदृष्ट्या ध्वनेरपि उक्तं भवति। तत्र च आमुं ध्वनिमेव नैयायिकाः शब्दत्वेन अङ्गीकुर्वन्ति। अतः तेषां शब्दानाम् अनित्यत्वं, तेषां मते शब्दानाम् अनित्यत्वं यस्य स्फोटस्य भाष्यकारेण शब्दत्वं यस्य ध्वनेः भाष्यकारेण शब्दत्वं प्रतिपादितं तादृशध्वनिमेव नैयायिकाः शब्दत्वेन अङ्गीकुर्वन्ति। तथा च तेषां शब्द अनित्यत्वं भवति। मीमांसकाः तु शब्दानां नित्यत्वं मन्यन्ते, किन्तु स्फोटः तैः न अङ्गीक्रियते। वैयाकरणानां मते तु शब्दस्य नित्यत्वमेव, शब्दः नित्यः। अतः स्फोटः एषः एव तेषां शब्दः इति निश्चयः मनसि वर्तते इति आवश्यकः। तत्र निश्चयस्थित्वा तत्र मताः उच्यन्ते। प्रथमं तावत् इदमुच्यते, शक्तिः उक्ता,
ലക്ഷണ ഉക്ത വ്യഞ്ജന ഉക്ത തത്ര വൃത്യാശ്രയഃ ശബ്ദഃ കഃ ഇതി സംശയः ജായते. വൃത്തിः സർവാപി വൃത്തയः ഉക്താः തത്ര വൃത്യാശ്രയः ശബ്ദः കः ഇതി സംശയः ജായते. തത്ര ഉച്യത്തെ നനു കോയം വൃത്യാശ്രയः ശബ്ദः വർണ്ണാः പ്രത്യേകമിതി ചേത് ന ദ്വിതീയാദിവർണ്ണോച്ചാരണ വൈയർത്ഥ്യാപത്തേः. വർണ്ണാः പ്രത്യേകം വൃത്യാശ്രയः അസ്തു. വർണ്ണः ഖടः ഇത്യുച്യते. തത്ര ഘകാരः കമ്പുഗ്രീവാദിമത് പദാർത്ഥവാചകः ശക്ത്യാശ്രയः വൃത്യാശ്രയः ഖടവാചകः ഇത്യസ്തു. ഘകാരः ഖടവാചകः ഇത്യസ്തു. ഘകാരः ഖടവാചകः തർहि അകാര ടകാരാദീനാം ഉച്ചാരണം വ്യർത്ഥം സ്യാത്. ഘകാരോച്ചാരണേനേവ ഖടരൂപസ്യ പദാർത്ഥസ്യ ജ്ഞാനാത് ടകാരാദീനാം ഉച്ചാരണം വ്യർത്ഥം സ്യാത്. അതः വർണ്ണാः പ്രത്യേകം വാചകः ഇതി വക്തും ന ശക്യത്തെ ദ്വിതീയാദിവർണ്ണോച്ചാരണ വൈയർത്ഥ്യാപത്തേः. ഏവം തർहि വർണ്ണസംഘാതः വാചകः ശബ്ദः അസ്തു. വർണ്ണസംഘാതः ഖകാരോത്തര അകാരോത്തര ടകാരോത്തര അകാരः ഖടः ഇതി വർണ്ണസംഘാതः വാചകः ശബ്ദः അസ്തു. വൃത്യാശ്രയः ശബ്ദः അസ്തു ഇതി ചേത് നാഭി വർണ്ണസംഘാതः ഉച്ചരിതപ്രധ്വംസിത്വേന യൗഗവദ്യ അസംഭവാത്. ന ച വർണ്ണസംഘാതः ന ച വർണ്ണസംഘാതः വൃത്യാശ്രയः ശബ്ദः. വൃത്യാശ്രയः ശബ്ദः വർണ്ണസംഘാതः വർണ്ണസമൂഹः സമുദായः ഇത്യപി വക്തും ന ശക്യത്തെ. വർണ്ണാനാം ഉച്ചരിതപ്രധ്വംസിത്വേന സമുദായ അഭാവാത് വർണ്ണാനാം ഉച്ചരിതപ്രധ്വംസിത്വേന ഘടപദാർത്ഥः ബോധനീയः. തത്ര ഘകാരः ഉച്ചരിതः തദുത്തരക്ഷണേ സഹ നഷ്ടः. അതः അകാരോച്ചാരണേ തത്ര ഖകാരः നാസ്തി. അകാരമുച്ചാര്യ തദപി നഷ്ടः. ടകാരോച്ചാരണേ ഖകാരോ നാസ്തി അകാരോപി നാസ്തി. ഏവം ച ഉച്ചാരണ ഉത്തരക്ഷണേ നാശസദ്ഭാവാത് വർണ്ണാനാം ഉച്ചരിതപ്രധ്വംസിത്വാത് ഉച്ചാരണ ഉത്തരക്ഷണേവ നാശാത് വർണ്ണാനാം സമുദായः ന ഭവതി. വർണ്ണാനാം സമുദായः ന ഭവതി സംഘാതः ന ഭവതി. അതः സംഘാതസ്യ വാചകത്വം അസ്തു. സംഘാതः വൃത്യാശ്രയः ശബ്ദः ഇത്യപി വക്തും ന ശക്യത്തെ. അസ്തു ഏവം നൈയായികാനാം മതേ അസ്തു. കുതः നൈയായികാനാം മതേ ശബ്ദസ്യ അനിത്യത്വം. ശബ്ദസ്യ അനിത്യത്വാത് ഉച്ചാരണാനന്തരക്ഷണേ നാശാത് പൂർവപൂർവവർണ്ണാः ന സന്തി ഇത്യതः സമുദായः തത്ര ന സ്യാത് ഇതി യദുക്തം തത് സാധു. വൈയാകരണാനാം മതേ കഥം ശബ്ദാനാം നിത്യത്വാത്. ശബ്ദാः നിത്യാः ശബ്ദം നിത്യം മന്യന്തെ വൈയാകരണാः. തഥാ ച തത്ര നിത്യത്വാത് കഥം സമുദായः ന സ്യാത്. സമുദായः തത്ര ഉപലഭ്യത്തെ ഏവ ഇതി ചേത് നിത്യപര്യായ ശബ്ദനിത്യവാചിനാം ശബ്ദ അനിത്യത്വവാചിനാം ഉഭയോः മതേ വർണ്ണാനാം അനിത്യത്വമേവ ഇതി അത്ര ഉച്യത്തെ. വർണ്ണാനാം അനിത്യത്വമേവ അഥവാ വർണ്ണാः ഉച്ചരിതപ്രധ്വംസിനः ഏവ ഭവന്തി മതദ്വയേപി ഇതി പ്രതിപാദ്യത്തെ. അഭിവ്യക്തേരുൽപത്തേർവാ ക്ഷണസ്ഥായിത്വാത് ക്ഷണസ്യ ക്ഷണാത്മകസ്യ കാലസ്യ പ്രത്യക്ഷത്വ അയോഗ്യത്വേന തദവച്ഛിന്നവർണ്ണസ്യാപി പ്രത്യക്ഷത്വ അപ്രത്യക്ഷത്വാത്. തദവച്ഛിന്നവർണ്ണസ്യാപി അപ്രത്യക്ഷത്വാത്. അഭിവ്യക്തേരുൽപത്തേർവാ കണ്ഠതാല്വാദിഷു ജാതേന പ്രയത്നേന അകാരാദയഃ വർണ്ണാः ഉത്പദ്യന്തെ ഇതി അനിത്യവാചിനാം മതം.
अकारादिषु कण्ठादिषु कण्ठतालुवादिषु स्थानेषु वायुअभिघातः जायते। तेन वायुअभिघातेन वर्णाः उत्पद्यन्ते। ततः वर्णानाम् उत्पत्तिः वर्तते। उत्पत्तिः अस्ति तर्हि नाशोऽपि वर्तते। एवञ्च वर्णानाम् उत्पत्तिः वर्तते इति अनित्यत्ववादिनां मतं। तस्मिन् पक्षे उत्पत्तिपक्षे तद्वत् अभिव्यक्तिपक्षेपि अभिव्यक्तिपक्षः कण्ठतालुवादिषु वायोः अभिघातात् अकारादयः वर्णाः अभिव्यञ्जन्ते। वर्णाः तत्र वर्तन्ते एव। अन्तर्गतः गुहात्रीणि निहितानि इत्येव उच्यते। पश्चात् वक्ष्यामि। तत्र वर्णाः तत्र तत्र वर्तन्ते, तेषाम् अभिव्यक्तिरेव क्रियते। अत्र पुस्तकं वर्तते, प्रकाशाभावे पुस्तकं द्रष्टुं न शक्यते। दीपे आगते तु पुस्तकं द्रष्टुं शक्यते। पुस्तकस्य उत्पादनं न कृतं, तत्र पुस्तकस्य अभिव्यक्तिरेव कृता। तद्वत् वर्णानाम् अभिव्यक्तिः इति वैयाकरणानां मतं। मतद्वयेपि वर्णानाम् उत्पत्तिः इति मते, वर्णानाम् अभिव्यक्तिः इति मते च मतद्वयेपि वर्णानां क्षणस्थायित्वात्। वर्णानां क्षणस्थायित्वमेव। को नाम क्षणः? पृथिव्यादिपदार्थानां यथा सूक्ष्मतरः सूक्ष्मतमः परमाणुः, तद्वत् कालस्य सूक्ष्मतर अवस्था क्षणम् इत्युच्यते, क्षणः इत्युच्यते। पृथिव्यादीनां पदार्थानाम् अन्तिमः सूक्ष्मतमः भवति परमाणुः। तद्वत् कालस्य सूक्ष्मतमः अंशः भवति क्षणः। वर्णानां क्षणस्थायित्वम्। एकः वर्णः उच्चरितः क्षणमेव तत्र तिष्ठति। तदनन्तरं तस्य ध्वंसः भवति, नाशः भवति। वर्णस्य क्षणस्थायित्वात्। क्षणस्य च प्रत्यक्षत्व अयोगात्। परमाणोः प्रत्यक्षत्वं नास्ति। तद्वदत्र कालविषयेपि क्षणस्य प्रत्यक्षत्वं नास्ति। क्षणस्य प्रत्यक्षत्व अभावात् तत्र विद्यमानस्य वर्णस्यापि प्रत्यक्षत्वं नास्ति। तदाश्रितस्य वर्णस्यापि प्रत्यक्षत्वं नास्ति। क्षणमात्रमेव वर्णः तिष्ठति, क्षणस्य प्रत्यक्षत्वं नास्ति। क्षणस्य प्रत्यक्षत्वाभावात् क्षणमात्रं तिष्ठतः वर्णस्यापि प्रत्यक्षत्वं नास्ति इति वर्णस्य अप्रत्यक्षत्वं। तथा च पूर्वपूर्व उक्तानां वर्णानाम् अप्रत्यक्षत्वात् किं नास्ति? तत्र सङ्घातः नास्ति, समुदायः नास्ति। अतः सङ्घायस्य वृत्त्याश्रयत्वम् इति वक्तुमपि न शक्यते। उत्तरोत्तरवर्णानाम् आनर्थक्यं स्यादित्यतः वर्णानां प्रत्येकं वाचकत्वम् इति वक्तुं न शक्यते। पूर्वपूर्ववर्णाः नास्ति इत्यतः समुदायः नास्ति इत्यतः समुदायस्यापि वृत्त्याश्रयत्वं वक्तुं न शक्यते इत्यायातम्। तदानीम् उच्चरितप्रध्वंसित्वात् इत्युक्तम्। तस्य अर्थः सम्यक् प्रतिपाद्यते। उच्चारण अधिकरणकाल उत्तरकालवृत्ति ध्वंसप्रतियोगित्वम् उच्चारणप्रध्वंसित्वम्। उच्चारण अधिकरणकालः उच्चारणस्य घ इति उच्चार्यते। उच्चारणस्य अधिकरणभूतः यः कालः तदुत्तरवर्ती यः कालः। उच्चारण अधिकरणभूतः कालः तदुत्तरवर्ती कालः। तदुत्तरवर्ती कालः तत्र वर्तते इति तद्वृत्ति। उत्तरकालवृत्ति नाशः ध्वंसः तस्य प्रतियोगी भवति वर्णः। वर्णः उच्चार्यते, तत्र उच्चारणाधिकरणः कालः वर्तते। तदुत्तरकालम् उच्चारणाधिकरणकाल उत्तरकालम् उच्चारणाधिकरणकाल उत्तरकालं तत्र वृत्ति तत्र वर्तते इति वृत्ति।
उच्चारणाधिकरणकाल उत्तरकाल वृत्ति भवति नाशः ध्वंसः उच्चारणकालः तदुत्तरकालः उत्तरकाले ध्वंसः भवति तथा च उच्चारणाधिकरणकाल उत्तरकाल वृत्ति ध्वंसः तस्य ध्वंसस्य नाशस्य प्रतियोगी भवति वर्णः इति वर्णस्यापि वर्णस्य नाशः नाशस्य प्रतियोगी भवति वर्णः वर्णस्य नाशः तथा च पूर्वपूर्ववर्णानां नाशात् समुदायः न भवति इति समुदायस्य वाचकत्वं वक्तुं न शक्यते किञ्च ईगो एणजि इत्यादि सूत्राणां वाक्यार्थबोधो न स्यात् तत्र पौर्वापर्यं वक्तुं न शक्यते इत्यादि दोषोऽपि वर्तते इत्युच्यते ईगो एणजि इत्यादौ तस्मिन्निति परिभाषा उपस्कृत वाक्यार्थे अयं पूर्वो अयं परः इति नष्टस्य प्रत्यक्ष विषय इदं शब्देन पौर्वापर्यव्यवहारस्य अयोगाच्च तत्र ईगो एणजि इत्युच्यते कीदृशः वाक्यार्थबोधः इकः स्थाने यण् स्यात् अजि संहितायां विषये ईदृशवाक्यार्थः कथं सिद्ध्यति इकः इति षष्ट्यन्तम् अजि इति सप्तम्यन्तम् अजि इति सप्तम्यन्तश्रवणेन तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषायाः उपस्थितिः अजि इति सप्तम्यन्तश्रवणात् सप्तम्यन्तीश्रवणरूपलिङ्गात् कस्य उपस्थितिः तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषायाः उपस्थितिः तथा च सप्तम्यन्ते परे अव्यवहितपूर्वस्य इकः एणादेशः स्यात् इत्यर्थः सप्तम्यन्ते परे अव्यवहितपूर्वस्य इकः एणादेशः स्यात् इत्युच्यते सुध्युपास्य इति उदाहरणम् उच्यते तत्र च सुधी उपास्य इति स्थिते सुधी ईकार उक्तः ईकारो नष्टः तदनन्तरम् उपास्य उपास्य इति उकार उच्यते तदा किं न कः नास्ति ईकारः तत्र नास्ति ईकारस्य उच्चारणप्रध्वंसित्वात् उकार उच्चारणकाले ईकारः सुधि इति ईकारः नास्ति तर्हि उकारः अच् तस्मिन् परे अव्यवहितपूर्वः भवति ईकारः इति कथं वक्तुं शक्यते उकार उच्चारणवेलायां तत्र ईकारः नास्ति तथा च ईकारस्य किं नास्ति उकार अपेक्षया अजपेक्षया अव्यवहितपूर्वत्वं नास्ति एवम् अव्यवहितपूर्वत्वात् तत्र इगो एणजि इति सूत्रस्य अर्थमेव वक्तुं न शक्यते अर्थबोधः न स्यात् किञ्च पूर्वपर इत्यादि शब्देन व्यवहारोऽपि न स्यात् पूर्वपूर्वम् उक्तः वर्णः नष्टः अतः उत्तरवर्ण उच्चारणवेलायां पूर्वेषां वर्णानाम् अभावात् अयं पूर्वः अयं परः इति वक्तुं न शक्यते उकारापेक्षया ईकारः पूर्वः ईकारापेक्षया उकारः परः इति व्यवहारः न सम्भवति किञ्च इदं शब्देन व्यवहारोऽपि न सम्भवति इति इदं शब्दः प्रत्यक्षवस्तुं बोधयति ईकारादयः नष्टाः यत्र शब्दाः नष्टाः तत्र प्रत्यक्षवाचिना इदं शब्देन व्यवहारोऽपि न सम्भवति तथा च वर्णानाम् उच्चरितप्रध्वंसित्वात् इगो एणजि इत्यादि सूत्राणाम् अर्थबोधः न स्यात् आजीपरे अव्यवहितपूर्वस्य इगः वक्तुम् अशक्यत्वात् अयं पूर्वः अयं परः इति पूर्वः परः इति व्यवहारोऽपि न सम्भवति इदं शब्देन व्यवहारोऽपि न सम्भवति इत्यादयः दोषाः अपि वर्तन्ते एवञ्च किमुक्तं भवति वर्णानां प्रत्येकं वाचकत्वं वक्तुं न शक्यते उत्तरवर्णानाम् उच्चारणवैयर्थ्यापत्तेः
वर्णसङ्घातः वाचकः शब्दः इत्यपि वक्तुं न शक्यते पूर्वपूर्ववर्णानाम् उच्चरितप्रध्वंसित्वात् तेषाम् अभावात्। किञ्च पदप्रत्यक्षमेव न स्यात्, तदपि वक्तव्यं, पदप्रत्यक्षमेव न स्यात् वर्णानां नाशसद्भावात् इति। तत्र एवं स्थिते एतादृशानां दोषाणां परिहारः नैयायिकैः अत्र उच्यते। उक्ताः दोषाः न सम्भवन्ति, पदप्रत्यक्षं भवति, शाब्दबोधोऽपि भवति। इगोणजित्यादौ शाब्दबोधो न स्यात् इत्युक्तं, शाब्दबोधोऽपि भवति। वर्णानाम् अनित्यत्वेऽपि पूर्वपूर्ववर्णानां नष्टत्वेऽपि पदप्रत्यक्षः भवति, शब्दात् अर्थबोधोऽपि भवति, शाब्दबोधोऽपि भवति इति नैयायिकैः उच्यते। तत्र तेषां मते त्रीणि कार्याणि उच्यन्ते। यत्तु तार्किकाः वर्णानाम् अनित्यत्वेऽपि उत्तरोत्तरवर्णे पूर्वपूर्ववर्णवत्वम् अव्यवहित उत्तरत्वसम्बन्धेन संस्कारवशात् गृह्यते इति पदस्य प्रत्यक्षत्वात् शाब्दबोधः। यत्तु तार्किकाः पदस्य प्रत्यक्षत्वात् शाब्दबोधः, यत्तु तार्किकाः वदन्ति शाब्दबोधः, शाब्दबोधः तत्र जायते कुतः? पदस्य प्रत्यक्षत्वात्। वर्णानाम् अनित्यत्वेऽपि तत्र पदस्य प्रत्यक्षत्वं भवति, पदस्य प्रत्यक्षत्वे च शाब्दबोधोऽपि भवति इति। कथं तत्र वर्णानाम् अनित्यत्वे कथं शाब्दबोधः इति चेत् उत्तरोत्तरवर्णे पूर्वपूर्ववर्णवत्वं गृह्यते इति। उत्तरोत्तरवर्णे पूर्वपूर्ववर्णवत्वं गृह्यते। खकार उच्चारितः तदनन्तरम् अकारोच्चारणवेलायां खकारपूर्ववत्वं, पूर्वेण युक्तं पूर्ववत्वं, पूर्वः अस्य अस्ति इति पूर्ववत्वम्, उत्तरोत्तरवर्णेषु पूर्वपूर्ववर्णवत्वं गृह्यते इति। उत्तरोत्तरवर्णेषु पूर्वपूर्ववर्णवत्वं गृह्यते। केन सम्बन्धेन गृह्यते? पूर्वपूर्ववर्णवत्वम् अव्यवहित उत्तरत्वसम्बन्धेन गृह्यते। अकारः उत्तरवर्णः, तदा पूर्ववर्ती आसीत् खकारः, तादृश पूर्वपूर्ववर्णवत्वं केन सम्बन्धेन गृह्यते? अव्यवहित उत्तरत्वसम्बन्धेन गृह्यते। अयं खकारः अव्यवहित उत्तरत्वसम्बन्धेन कुत्र गृह्यते? अकारे गृह्यते। खकारस्य अव्यवहित उत्तरत्वसम्बन्धेन अकारे ग्रहणं भवति। य अव्यवहित उत्तरत्वसम्बन्धः कथं भवति? संस्कारवशात् भवति इति। खकार उच्चारितः, खकारो नष्टः। इदानीं तत्र परस्य पूर्वपूर्ववर्णवत्वं कथं वक्तुं शक्यते? पूर्वपूर्ववर्णवत्वम् अव्यवहितपरत्वसम्बन्धेन उत्तरत्वसम्बन्धेन कथं वक्तुं शक्यते इति चेत् संस्कारवशात् इति। खकारः उच्चारितः, उत्तरक्षणे खकारो नष्टः भवति तत्र परन्तु किं वर्तते? संस्कारः वर्तते। संस्कारस्य नाशः नास्ति। खकारः उच्चरितः, खकारः उत्तरक्षणे नष्टः, तथापि तस्य संस्कारः तत्र वर्तते। तादृशं संस्कारं गृहीत्वा एवं वक्तव्यं। खकारः उच्चार्यते, तदुत्तरक्षणे खकारः नष्टः, अकारः उच्चरितः, खकारपूर्ववत्वेन आकारः गृह्यते। खकारस्य संस्कारः तत्र वर्तते, तं संस्कारं गृहीत्वा खकारपूर्ववत्वेन आकारः गृह्यते। तदनन्तरं टकारः उच्चार्यते। टकार उच्चारणसमये खकारो नष्टः, अकारोऽपि नष्टः, तथापि संस्कारः तत्र वर्तते। तथा च खकारवत्वम् अकारे, खकार अकारवत्वं
ടകാരെ ഖകാര അകാര ടകാരവത്വം അന്തിമേ അകാരെ ഇതി സർവേഷാം വർണ്ണാനാം സംസ്കാരദ്വാരാ ഗ്രഹണാത് തത്ര കിം വർത്തതെ പദസ്യ പ്രത്യക്ഷത്വം വർത്തതെ പദപ്രത്യക്ഷത്വാത് കിം ജായത്തെ ശബ്ദബോധോപി ജായത്തെ ഇതി ദോഷഃ നാസ്തി ഇതി പ്രഥമഃ പക്ഷഃ. ദ്വിതീയപക്ഷഃ യദ്വാ പൂർവപൂർവവർണ്ണജാഃ ശബ്ദാഃ ശബ്ദന്യായേന ചരമവർണ്ണപര്യന്തം ചരമവർണ്ണപ്രത്യക്ഷപര്യന്തം ജായമാനാ ഏവ സന്തി ന പദപ്രത്യക്ഷ അനുപപത്തിഃ. പദപ്രത്യക്ഷ അനുപപത്തിഃ ന ഭവതി. പദപ്രത്യക്ഷം ഭവത്യവ. കഥം? പൂർവപൂർവവർണ്ണജാഃ ശബ്ദാഃ ഉത്തരോത്തരവർണ്ണ പ്രത്യക്ഷേ ജായമാനാഃ ഏവ വർത്തന്തെ ഇതി. കഥം ജായമാനാഃ ഏവ വർത്തന്തെ? ശബ്ദജ ശബ്ദന്യായേന. ശബ്ദജ ശബ്ദന്യായഃ വീചീതരംഗം ന്യായഃ. തത്ര വാപ്യം പാഷാണഖണ്ഡഃ പ്രക്ഷിപ്തഃ തത്ര ജായते വീചി ജായते തരംഗഃ ജായते തസ്യ നഷ്ടേ തസ്മാത് അപരഃ തരംഗഃ ജായते തസ്യാപി നഷ്ടേ അപരതരംഗഃ ജായते ഇതി തീരപര്യന്തം തരംഗാഃ ജായമാനാഃ ഏവ ഭവന്തി. തദ്വത് വർണ്ണാഃ അപി ഉച്ചാരണാനന്തരം യദ്യപി നഷ്ടഃ തഥാപി പുനഃ പുനഃ ജായമാനാഃ ഏവ വർത്തന്തെ. ഖകാര ഉച്ചരിതഃ ഖകാരഃ നഷ്ടഃ. അകാരോച്ചാരണവേളായാം ഖകാരാത് അപരഖകാരഃ ജാതഃ. ടകാരോച്ചാരണവേളായാം അകാരാത് അപരഹകാരഃ ജായते ടകാരാത് അപരഃ ടകാരः ജായते ഇത്യേവം രീതിയാ ശബ്ദജാഃ ശബ്ദാഃ ശബ്ദാത് ശബ്ദാഃ ജായन्ते ഇതി ശബ്ദജ ശബ്ദന്യായേന അഥവാ വീചിതരംഗന്യായേന അന്തിമവർണ്ണ ഉച്ചാരണവേളാ പര്യന്തം അന്തിമ ശബ്ദ ഉച്ചാരണ പര്യന്തം പൂർവപൂർവശബ്ദാഃ പൂർവപൂർവവർണ്ണാഃ ജായन्ते एव जायमानाः एव तिष्ठन्ति. अतः पदप्रत्यक्षं भवति. पदप्रत्यक्षेण च शाब्दबोधोऽपि भवति इति तेषां द्वितीयं मतम्. तृतीयस्तु यद्वा पूर्वपूर्ववर्णानुभवजन्यसंस्कार सध्रीचेन चरमावयववर्ण अनुभवतः शाब्दबोधः इत्याहुः नैयायिकाः इत्याहुः. तृतीयः यद्वा पूर्वपूर्ववर्ण अनुभवजन्य संस्कारः. पूर्वपूर्ववर्ण अनुभवः कदा खकारः उच्चार्यते तदा खकारस्य अनुभवः अनुभवजन्यः संस्कारः अनुभवात् संस्कारः जायते. यदा खकार उच्चार्यते तदानीं खकारस्य अनुभवः वर्तते. तदनन्तरं तस्य नष्टेऽपि तस्मात् कः जायते संस्कारः जायते. संस्कारः जायते जन्यते संस्कारः जन्यः भवति. एवं खकारे नष्टेऽपि तत्र खकारस्य संस्कारः वर्तते. अकारे नष्टेऽपि अकारस्य संस्कारः वर्तते. टकारे नष्टेऽपि टकारस्य संस्कारः वर्तते. इति चरमवर्णपर्यन्तं संस्काराः वर्तन्ते. तैः संस्कारैः सत्त्रीचेन सह युगपत् अन्तिमवर्ण अनुभवेन अन्तिमवर्णस्य अनुभवः एव वर्तते. अन्तिमवर्णस्य अनुभवः केन सह भवति? एतानां वर्णानां सध्रीचेन सह युगपत् भवति. तेन च पदप्रत्यक्षं भवति शब्दबोधोऽपि भवति. इदानीम् अयं संशयः स्यात् प्रथमपक्षस्य द्वितीयपक्षस्य च को भेदः इति. प्रथमपक्षेऽपि संस्कारः जायते अन्तिमपक्षेऽपि संस्कारः जायते. प्रथमपक्षेऽपि चरमवर्णे किं संस्काराणाम् आनुपूर्वी वर्तते. पूर्वपूर्ववर्णानां संस्कारः चरमवर्णपर्यन्तं तिष्ठति. अत्रापि एवमेव उक्तं.
को भेदः इति चेत् प्रथमपक्षे पूर्ववर्णेन प्रथमवर्णेन जातः संस्कारः कुत्र वर्तते? द्वितीयवर्णे अनुवर्तते। तृतीयवर्णे तु द्वितीयवर्णस्य प्रथमवर्णस्य च संस्कारः अनुवर्तते। एवं चरमवर्णपर्यन्तं प्रथमवर्णादारभ्य यः संस्कारः जातः तेषां सर्वेषां संस्काराणाम् अनुवर्तनं भवति। तृतीयपक्षे तु एवं नास्ति। तृतीयपक्षे खकारः नष्टः, तस्य स्मरणं तत्र वर्तते। अकारः नष्टः, तस्य स्मरणं न वर्तते। स्मरणं न अनुवर्तते, स्मरणं न उत्तरत्र अनुवर्तते, केवलं स्मरणं तत्र वर्तते। तेषां सर्वेषां स्मरणानां सह, सर्वैः स्मरणैः सह अन्तिमवर्ण उच्चारणेन, अन्तिमवर्ण अनुभवेन किं जायते? शाब्दबोधः जायते। एवञ्च प्रथमपक्षे संस्कारः अनुवर्तते चरमवर्णपर्यन्तं, तृतीयपक्षे तु एवं न अनुवर्तते इति भेदः वर्तते। एवं त्रिप्रकारेण पदप्रत्यक्षं भवति, शाब्दबोधश्च भवति इति वर्णानाम् अनित्यत्वेपि वर्णानाम् उच्चरितप्रध्वंसित्वेपि नास्ति दोषः इति वैयाकरणानाम् इति नैयायिकानां मतं। तत्र उच्यते तन्न इदमुक्तं न समीचीनम्, उक्तं नैयायिकानां मतं न समीचीनम् इति। कुतः? आद्ये अयं पूर्वो अयं परः इत्यभिलाप असम्भवेन अव्यवहित उत्तरत्वसम्बन्ध अयोगात्। आद्यपक्षः कः? आद्यपक्षः वर्णानाम् उच्चरितध्वंसित्वेपि तत्र संस्कारः वर्तते। सः संस्कारः अव्यवहित उत्तरत्वसम्बन्धेन चरमवर्णपर्यन्तं तिष्ठति इति। अव्यवहित उत्तरत्वसम्बन्धेन नष्टं वर्णम् अधिकृत्य अव्यवहित उत्तरत्वसम्बन्धः वक्तुं न शक्यते। खकारः तत्र नास्ति, खकारः नष्टः। पुनः कथम् आकारेण सह कस्य अव्यवहितपूर्वत्वं वक्तुं शक्यते? अव्यवहितपूर्वत्वम् अव्यवहित उत्तरत्वसम्बन्धं, पूर्ववर्णस्य अव्यवहित उत्तरत्वसम्बन्धत्वं। पूर्ववर्णः इदानीं नास्ति, कथं तस्य अव्यवहित उत्तरत्वसम्बन्धं वक्तुं शक्यते? तादृशसम्बन्ध एव न भवति। तादृशसम्बन्ध अभावात् अव्यवहित उत्तरत्वसम्बन्धेन चरमवर्ण उच्चारणेन वाक्यार्थबोधः शब्दार्थबोधः भवति, शब्दबोधः भवति इति यद् उक्तं तन्न समीचीनं भवति। तदेव उच्यते अनन्तरेण वाक्येन अपि। नष्टविद्यमानयोः अव्यवहित उत्तरत्वसम्बन्धस्य वक्तुम् अशक्यत्वात्। नष्टविद्यमानयोः एकः वर्णः नष्टः, अपरः अत्र स्थीयते, खकारः नष्टः, अकारः अत्र वर्तते। एवं नष्टविद्यमानवर्णयोः किं वक्तुं न शक्यते? अव्यवहित उत्तरपूर्वत्वं वक्तुमपि न शक्यते। नष्टविद्यमानयोः वर्णयोः अव्यवहितपूर्वत्वं वा अव्यवहितपरत्वं वा वक्तुं न शक्यते इति न शक्यते। द्वितीयेपि शब्दन्यायेन पदप्रत्यक्ष उपपादनेपि पदस्य अविद्यमानत्वेन तत्र शक्ति आश्रयत्वस्य ग्रह अनुपपत्तेः। द्वितीयपक्षे शब्दन्यायेन खकारादयः अन्तिमवर्णोच्चारणपर्यन्तं जायमानाः एव तिष्ठन्ति इत्युक्तं। तस्मिन् पक्षे यद्यपि वर्णानां पुनः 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 जायमानत्वात् चरमवर्णपर्यन्तं तेषां तत्र स्थितिः वर्तते इत्यतः पदप्रत्यक्षं स्यात्, परन्तु तत्र पदं न स्यात्। अस्माकं बुद्धौ पदप्रत्यक्षं स्यात्। खकारः वर्तते, खकारः वर्तते, अकारः वर्तते, टकारः वर्तते इत्यादि बुद्ध्या तत्र पदस्य प्रत्यक्षत्वं वक्तुं न शक्यते, बुद्धावेव।
ततः वस्तुतः तत्र किं नास्ति, पदत्वं तत्र नास्ति। नष्टवर्णानां विद्यमानवर्णानां च युगपद किं नास्ति, पदत्वं तत्र नास्ति। एवं पदत्व अभावः पदत्वस्य वक्तुम् अशक्यत्वात् शाब्दबोधः न स्यात्, अथवा पदस्य वक्तुम् अशक्यत्वात् तादृशस्य पदस्य वृत्ति आश्रयत्वं वक्तुं न शक्यते। विद्यमानस्य पदार्थस्य एव आश्रयत्वं वक्तुं शक्यते, विद्यमानस्य पदार्थस्य एव आश्रयत्वं वक्तुं शक्यते। अत्र पुस्तकं वर्तते, मम हस्तस्य आश्रयः भवति, तत्र विद्यमानस्य पुस्तकस्यैव हस्ताश्रयत्वं वक्तुं शक्यते। अत्र यद्यपि पदप्रत्यक्षं बुद्धौ जायते तथापि पदं तत्र नास्ति। तथा च अविद्यमानस्य पदस्य किं वक्तुं न शक्यते, वृत्त्याश्रयत्वं वक्तुं न शक्यते इति द्वितीयपक्षोऽपि दुष्टः। अविद्यमाने आश्रयत्व अंगीकारे नष्टो खडो जलवान् इत्याद्यापत्तश्च। अविद्यमानस्य आधारत्व कल्पने, आश्रयत्व कल्पने, पदमत्र नास्ति। तादृशम् अविद्यमानं पदं किं भवति, वृत्त्याश्रयः भवति, शक्तेः आश्रयः भवति इत्युच्यते। तर्हि अविद्यमानं पदं वृत्तेः आश्रयः भवति, शक्तेराश्रयः भवति इति यद्युच्यते तर्हि अविद्यमानः खडः जलाश्रयः स्यात्। अविद्यमानः खडः जलवान्, खडः अत्र नास्ति, खडः विद्यमानः, तस्मिन् खडे किं वर्तते, जलं वर्तते इति अविद्यमानः खडः जलाश्रयः इत्यादि बोधापत्तिः इत्यपि दोषः। अथ तृतीयपक्षे, तृतीये येन क्रमेण अनुभवः तेनैव क्रमेण तत्संस्कारस्थितिः इत्यत्र विनिगमक अभावात् सरोरसः नदीदीनः इत्यादौ विपरीतसंस्कार उद्बोधेन प्रत्येकम् अन्यार्थप्रतीत्यापत्तेः। तृतीयेऽपि अन्यार्थप्रतीत्यापत्तेः। तृतीयपक्षः कः, तृतीयपक्षः खकारः नष्टः, खकारस्य संस्कारः तत्र वर्तते, अकारो नष्टः, अकारस्य संस्कारः वर्तते, टकारो नष्टः, टकारस्य संस्कारः वर्तते इति रीत्या तेषां संस्कारसद्रीजीनेन अन्तिमवर्णेन पदप्रत्यक्षः भवति इत्युच्यते। तस्मिन् पक्षेऽपि सरः रसः नदी दीनः इत्यादौ प्रत्येकम् अन्यार्थप्रतीत्यापत्तिः, प्रत्येकम् अन्यार्थप्रतीत्यापत्तिः। सरः इत्युक्ते अन्यार्थस्य रसस्य प्रतीत्यापत्तिः, रसः इत्युक्ते अन्यस्य सरसः प्रतीत्यापत्तिः, नदी इत्युक्ते अन्यस्य दीन इत्यस्य प्रतीत्यापत्तिः, दीन इत्युक्ते अन्यस्य नदी इत्यस्य प्रतीत्यापत्तिः, अन्यप्रतीत्यापत्तिः, अन्यार्थप्रतीत्यापत्तिः। कुतः अन्यार्थप्रतीत्यापत्तिः भवति, येन क्रमेण अनुभवः तेनैव क्रमेण तत् संस्कारः इत्यत्र विनिगमक अभावात्। येन क्रमेण अनुभवः, खकारः उच्चार्यते तदानीं खकारस्य अनुभवः, येन क्रमेण अनुभवः तेनैव क्रमेण संस्कारः भवति, तेनैव क्रमेण तस्य स्मरणं भवति इत्यत्र विनिगमकत्वं किमपि नास्ति। खकारस्य अनुभवः प्रथमं जातः, अत्र सरोरसः इत्यत्र सकारः उच्चारितः, सकारस्य अनुभवः तत्र जायते, सकारो नष्टः, सकारस्य स्मरणं तत्र वर्तते, संस्कारः तत्र वर्तते। तदनन्तरं रेफः उच्चारितः, रेफस्य अनुभवः तत्र वर्तते, तस्यापि पुनः नाशे सति संस्कारः। तत्र अस्माकं किं वर्तते, सकारस्य संस्कारो वर्तते, रेफस्यापि संस्कारः वर्तते, परन्तु सकारस्य संस्कारः पूर्वम् आवश्यकं, रेफस्य संस्कारः परत्वेन आवश्यकः इति तयोः पौर्वापर्यं वक्तुं न शक्यते। पौर्वापर्यं कदाचित् विपरीतोपि स्यात्,
विपरीतः स्यात्। एवं वैपरीत्ये सति येन क्रमेण अनुभवः जातः तेनैव क्रमेण संस्कारः इत्यत्र प्रमाणाभावात् विपरीतरीत्या अपि संस्कारः स्यात्।